दशमस्कन्धः अतैकोनत्रिंशोऽध्यायः 29th chapter रागं करहरप्रिया श्रीशुक उवाच भगवान् पिता रात्रिः शरदुत्फुल्लमल्लिकाः वीक्ष्यरन्तुं मनश्चक्रे योगमायामुपाश्रितः तनोऽनुराजककुबक्करैर्मुखं प्राच्या विनिर्वन्नरुणीनुशन्तमये सचर्षणीनामुदकाचुचो मृजन् प्रियः प्रियाया इव दीर्घदर्शनः दृष्ट्वा कुमुद्वन्तमखण्डमण्डलम् रमाननाभं नवकुङ्कुमारुणम् वनं जगत्कोमलगोभिरञ्जितं जगौकलं वामदृशा मनोहरम् निशम्य गीतं तदनङ्गवर्धनम् प्रजस्त्रियः कृष्णगृहीतमानसा आजग्मुरन्योन्यमलक्षितोद्यमाः स यत्प्रकान्तो जवलोलकुण्डलाः दुहन्त्योऽभिययुक्ताश्चित् दोहं नीत्वा समुत्सुकाः पयोधिसृत्य संयावम् अनुद्वास्या परायुः परिवेशयन्त्यस्तद्दित्वा पाययन्त्य शिशून्वयः शुश्रूषन्त्यः पतीन् काश्चित् अष्टन्त्योपास्य भोजनम् लिम्पन्त्य प्रमृजन्त्योऽन्याञ्चन्त्य काश्च लोचने व्यत्यस्तवस्त्राभरणाः काश्चित् कृष्णातिकं ययुः सा वार्यमाणा पतिभिः पितृभिः भ्रातृबन्धुभिः गोविन्दापहृतात्मानः नान्यवर्तन्त मोहिताः अन्तर्गृहगता काश्चित् गोप्यो लब्धविनिर्गमाः कृष्णं तद्भावनायुक्ता दद्युर्मीलितलोचनाः दुस्सह प्रेष्टविरह तीव्रता पदुता शुभाः ज्ञानप्राप्ताच्युताश्लेष निर्वृत्या क्षीणमङ्गलाः तमेव परमात्मानं जारबुद्ध्यापि सङ्गताः जहुर्गुणमयं देहं सद्यः प्रक्षीणबन्धनाः राजोवाच कृष्णं विदुः परं कान्तं न तु ब्रह्मदया मुने गुणप्रवाहो परमः तासां गुणधियां कथम् श्रीशुकोवाच उक्तं पुरस्तादे दत्ते चैत्यसिद्धिं यदागतः द्विषन्नपि ऋषिकेशं किमुतादोक्षज प्रियाः प्रीणामि श्रेयसार्थाय भक्तिर्भगवतो नृभ्ययस्या प्रमेयस्य निर्गुणस्य गुणात्मनः कामं क्रोधं भयं स्नेहं ऐक्यं सौहृदमेव च नित्यं मरो विदधतो यान्ति तन्मयतां हिते न चैवं विस्मयः कार्यो भवता भगवद्यजे योगेश्वरेश्वरे कृष्णे यत एतद्विमुच्यते तादृष्ट्वाधिगमायाता भगवान् प्रजयोषितः अवदद्वदतां श्रेष्ठः वाचं पेशयति मोहयन् श्रीभगवानुवाच रागं मोहनं स्वागतं वो महाभागाय प्रियं किं करवाणि वः कृतस्यानामयं कच्चित् भूत आगमनकारणम् रजन्येष घोररूपा घोरसत्त्वनिषेविता प्रतियादव्रजं नेहातेयं स्त्रीभिः सुमध्यमाः आदरः पितरः पुत्रा भ्रातरः पतयश्च वः विचिन्वन्तो यपश्यन्तो मा कृड्वं बन्धुसाध्वसम् दृष्टं मनं कुसुमितं रागेशकररञ्जितं यमुनानिलनीलैजत्तरुपल्लवशोभितं तद्यातमाचिरं गोष्ठं शुश्रूषध्वं बतीं सतीः क्रन्दन्ति वत्सा बालाश्च तान् पायत दुःख्यत अथवा मदभिस्नेहात् भवत्यो यन्त्रिताशयाः आगतायुपपन्नं वः प्रीयन्ते मयि जन्तवः कर्तु शुश्रूषणं स्त्रीणां परोधन्मोह्यमायया तद्बन्धूनां च कल्याण्यः प्रजानां च अनुपोषणं दुःशीलो दुर्भगो वृद्धः जनो रोगी यदनोऽपि वा पतिस्त्रीवर्णः तज्ञो लोके सुविरपातके स्वर्ग्यं यशस्यं च फल्गुकृच्छ्रं भयावहं जुगुप्सितं च सर्वत्र औपपत्यं कुलस्त्रियाः श्रवणात् दर्शनात् ध्यानात् मयि भावो नुकीर्तनात् न तथा सन्निकर्षेण तदयात ततो गृहान् श्रीशुकोवाच रागं सिन्धुभैरवी इति विप्रियमाकर्ण्य गोप्यो गोविन्दभाषितम् विषन्ना भक्तसङ्कल्पाः चित्तापापुः दुरत्यया
कृत्वा मुखान्यवशुश्वसनेन शुष्यत् बिम्बाधराणि चरणेन भुवं लिखन्त्यः अस्त्रैरुपातमशिभिः कुचकुङ्कुमानि तस्तुर्मृजन्त्य उरुदुःखवरास्मतूष्णे प्रेष्टं प्रियेतरमिव प्रतिभाषमानम् कृष्णं ददर्थ विनिवर्तित सर्वकामाः नेत्रे विमृज्य हृदितोपगते स्म किञ्चित् संरम्भगद्गिरगिरो संरम्भगद्गदगिरो ब्रुवतानुरक्ताः गोप्य ऊचुः रागं तोळं मैवं विभोर्हति भवान् गतितुं नृशंसम् सन्त्यज्य सर्वविषयान् तव पादमूलम् भक्ता भजस्व दुरवग्रहमात्यजास्मान् देवो यतादिपुरुषो भजते मुमुक्षो यत्पत्यपत्य सुहृदामनुवृत्तिरङ्ग स्त्रीणां स्वधर्म इति धर्मविदात्मयोक्तम् अस्त्वेवमेतदुपदेशपदे त्वयीशे पृष्टो भवान् तनुभृतां किल बन्धुरात्मा कुर्वन्ति हि त्वयि रतिं कुशला स्व आत्मन् नित्यप्रिये पतिसुधार्तिभिरार्तिदैक्यम् तन्न प्रसीद परमेश्वरामास्मज्ञा आशावृतां त्वयि चिराद अरविन्दनेत्र चित्तं सुखेन भवता पहृतं गृहेषु यन्निर्विशत्युतकरामपि गृह्य कृत्य पादौ पदं न चलतस्तव पादमूलाद् यामः कथं व्रजमथो करवाम किम् सिञ्जागनस्पदधरामृतपूरकेन हासावलोककलगीतजहृक्षयाग्निम् नो चेद्वयं विरहजागृपयुक्तरेण ध्यानेन याम पदयोः पदवीं सखेते गर्ह्यं भुजाक्षा तव पादतलं रमाया तद्दक्षणं क्वचिदरण्यजनप्रियस्य अस्प्राक्ष्पदद्यकृतिनान्यसमक्षमङ्ग स्थातुं त्वया विरमितावत पारयामः श्रीर्यत्पदामुदरजश्च कने तुलस्या लब्ध्वापि वक्षसि पदं किल भृत्यजुष्टम् यस्यास्ववीक्षणकृतेऽन्यसुरप्रयास तद्वद्वयं च तव पादरज प्रपन्नाः तन्नः प्रसीद वृजिनार्दन तेऽङ्घ्रिमूलम् प्राप्ता विसृज्यत् वसति स्वदुपासनाशाः त्वत्सुन्दरस्मितनिरीक्षण तीव्रकारणा तप्तात्मना पुरुषभूषणा देहि दास्यम् भिक्ष्यालकावृतमुखं तव कुण्डलश्री गण्डस्थलाधरसुतं हसितावलोकम् दत्ता भयं च भुजदण्डयुगं विलोक्य वक्षश्रिये करमणं च भवामदास्यः कास्यङ्गते कलपदायतमूर्छितेन सम्मोहितार्यचरितान्न चले त्रिलोक्या त्रैलोक्यसौभगमदं च निरीक्ष्य रूपम् यद्गोद्विजद्रुममृगाः पुलकान्यबिभ्रन् व्यक्तं भवान् व्रजभयार्तिहरोऽभिजातो देवो यथादिपुरुषसुरलोकगोप्ता तन्नो निदेहि करपङ्कजम् आर्तमर्दो तप्तस्तनेषु च शिरस्यु च किङ्करी श्री शुक उवाच रागं सिन्धुभैरवी इति विक्लवितं तासां शुक्त्वा योगेश्वरेश्वरः रहस्य सदयं गोपीः आत्मा रामोऽप्यरे रमत
ताभिः समेताभिरुदारचेष्टितः प्रियेक्षणोत्फुल्लमुखीभिरच्युतः उदारहासद्विजकुन्ददीदिभिः व्यरोचतैनाकैवोडुबिल्वृतः उपगीयमान उद्गायन् वनिता शतयूतवः मालां बिभ्रद्वैजयन्ती यचरन्मण्डयन् वनम् नद्या पुलिनमाविश्य गोपीभिः इममामुखम् प्रेमे दत्तरलानन्द कुमुदामोदवायुना बाहुप्रसार परिरम्भ करालकोरुवीनिस्तनालभन नर्मनखाग्रपातैः शैल्यावलोक हसिते व्रज सुन्दरीणा संभयन् रतिपतिं रमयाञ्चकार एवं भगवतः कृष्णात् लब्धमाना महात्मनः आत्मानं मेनिरे स्त्रीणामानिन्योऽभ्यधिकम् तासां तत्सौभगमतं वीक्ष्यमानं च केशवः प्रशमाय प्रसादाय तत्रैव अन्तरदीयत श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे भगवतो रासक्रीडावर्णनं नाम एकोनत्रिंशोऽध्यायः। श्री हरये नमः, श्री हरये नमः, श्री हरये नमः। गोपिका जीवनस्मरणं गोविंद गोविंद रासविहारी लाल की जय। प्रेम केंद्र सद्गुरुनाथ महाराज की जय।